नमस्ते प्रियमित्राणि सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः डॉक्टर मारार्जी। अर्धमूल्ये स्कूटर यानानि गृहोपकरणानि च वाग्दानं कृत्वा वञ्चयिता अनन्तकृष्णः कारागृहं गतः। अस्मिन् व्यवहारे सः द्वितीयः आगस्कारी भवति। प्रथम तृतीय आगस्कारौ अन्ताराष्ट्र सायिग्रामस्य निदेशकः अनन्तकुमार, विरद जस्टिस CN रामचन्द्रन नायर च भवतः। कोल्लम कोट्टारक्कर कण्णूर नगरेषु नूतन IT पार्क प्रौद्योगिक स्थलानि स्थापयन्तीति केरल राज्य आयव्यय पत्रके वित्तमन्त्री श्री बालगोपाल महोदयः प्रस्तौत्। एतदर्थं 390 कोटी रूप्यकाणां पद्धतिमपि सः प्रस्तावयति स्म। आलप्पुळ जिल्लायाः कायंकुळं देशात् आरभ्य तमिळ्नाडु राज्यस्य तूत्तुकुडी पर्यन्तं नूतनरथ्यायाः प्रारम्भ प्रवर्तनानि समारभत। प्राथमिकपद्धत्यां कायंकुळं, अडूर, पत्तनापुरं, पुनलूर नगराणां बन्धयित्वा प्रवर्तमानस्य KP रोड मार्गस्य विस्तारं कृत्वा चतुर्नाळिका मार्गः भविष्यतीति कथ्यते। कोल्लम तिरुमंगलम रथ्यायां पुनलूर तेन्मल भागस्य विस्तारं करोतीति पठने सूचयति। तूत्तुकुडी कोच्चि नौयानस्थानेषु वस्तुनः गमनागमनमेव अतीव प्राधान्येन कल्प्यते। धन्यवादः।